श्रीमद् रामायणे सुन्दरकाण्डे 61तमः सर्गः। ततो जाम्बवतो वाक्यम् अगृह्णन्तवनौकसः अङ्गदप्रमुखा वीरा हनूमां च महाकपिः प्रीतिमन्तस्ततः सर्वे वायुपुत्रपुरःसराः महेन्द्राग्रं परित्यज्य पुप्लुवुप्लवगर्षभाः मेरुमन्दरसङ्काशा मत्ता इव महागजाः छादयन्त इवाकाशं महाकाय महाबलाः सभाज्यमानं भूतैस्तं आत्मवन्तं महाबलं हनुमन्तं महावेगं वहन्तैव दृष्टिभिः राघवे चार्थनिर्वृत्तिं कर्तुं च परमं यशः समाधाय समृद्धात्ताः कर्मसिद्धिभिरुन्नताः प्रियाज्ञानोन्मुखाः सर्वे सर्वे युद्धाभिनन्दिनः सर्वे रामप्रतीकारे निश्चितार्था मनस्विनः प्लवमानाकमुत्पत्य ततस्ते काननौकसः नन्दनोपं आसेदुः वनं द्रुमलतायुतं यत्तन्मधुवनं नाम सुग्रीवस्याभिरक्षितम् अदृश्यं सर्वभूतानां सर्वभूतमनोहरम् यद्रक्षति महावीर्यः सदा दधिमुखः कपिः मातुलः कपिमुख्यस्य सुग्रीवस्य महात्मनः ते तद्वनमुपागम्य बभूवुः परमोत्कटाः वानरा वानरेन्द्रस्य मनःकान्ततमं महत् ततस्ते वानरा हृष्टा दृष्ट्वा मधुवनं महत् कुमारम् अभ्ययाचन्त मधूनि मधुपिङ्गलाः ततः कुमारस्तान् वृद्धान् जाम्बवत्प्रमुखान् कपीन् अनुमान्य ददौ तेषां निसर्गं मधुभक्षणे ततश्चानुमताः सर्वे सम्प्रहृष्टा वनौकसः मुदिता प्रेरिताश्चापि प्रनृत्यन्तो भवंस्ततः गायन्ति केचित् प्रणमन्ति केचित् नृत्यन्ति केचित् प्रहसन्ति केचित् पतन्ति केचित् विचरन्ति केचित् प्लवन्ति केचित् प्रलपन्ति केचित् परस्परं केचिदुपाश्रयन्ते परस्परं केचिदुपाक्रमन्ते परस्परं केचिदुपब्रुवन्ते परस्परं केचिदुपारमन्ते द्रुमाद्रुमं केचिदभिद्रवन्ति क्षितौ नगाग्राणि पतन्ति केचित् महीतलात् केचिदुदीर्णवेगा महाद्रुमाग्राण्यभिसम्पतन्ति गायन्तमन्यप्रहसन्नुपैति हसन्तमन्यप्ररुदन्नुपैति रुदन्तमन्यप्रणदन्त्युपैति नदन्तमन्यप्रणुदन्नुपैति समाकुलं तत्कपिसैन्यमासीत् मधुप्रपानोत्कटसत्त्वचेष्टं न चात्र कच्चिन्न बभूव मत्तो न चात्र कच्चिन्न बभूव तृप्तः ततो वनं तैः परिभक्ष्यमानं द्रुमां च विध्वंसितपत्रपुष्पान् समीक्षकोपाद्धतिवक्त्रनाम निवारयामास कपिः कपिंस्तान् सतैः प्रवृद्धैः परिभत्स्यमानो वनस्य गोप्ता हरिवीरवृद्धः चकार भूयो मतिमुग्रतेजा वनस्य रक्षां प्रतिवानरेभ्यः उवाच कांचित् परुषाणि दृष्टम् असक्तमन्यां च तलैर्जगान समेत्य कैश्चित् कलहं चकार तथैव साम्नोपजगाम कांचित्। सतैर्मदात् सम्परिवार्य वाक्यैः बलाच्च तेन प्रतिवार्यमाणैः प्रदर्शितस्त्यक्तभयैः समेत्य प्रकृष्यते चाप्यनवेक्ष्य दोषं न कैस्तु दन्तो दशनैर्दशन्तः तलैश्च पादैश्च समापयन्तः मदात् कपिं तं कपयः समग्रा महावनं निर्विषयं च चक्रुः। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 61तमः सर्गः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। आञ्जनेयमूर्ति की जय। सद्गुरुनाथ महाराज की जय।